ओम श्री गुरुभ्यो नमः। हरिः ओम। अथ ध्यानम्। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रम् राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं दशमं दशकं सृष्टिवैविध्यवर्णनम्। वैकुण्ठवर्धितबलोऽथ भवत्प्रसादात् अम्भोजयोनिरसृजत् किल जीवदेहान्। स्थास्नूनि भूरुहमयानि तथातिरश्चाम् जातिं मनुष्यनिवहानपि देवभेदान्। मिथ्याग्रहास्मि मतिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां सृष्ट्वा उद्दामतामसपदार्थविधानदूनः तेने त्वदीयचरणस्मरणौ विशुद्ध्यै तावत् ससर्जमनसासनकं सनन्दम् भूयः सनातनमुनिं च सनत्कुमारम् ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिका जगृहुर्नवाणीम् तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमध्यतो जनिमृडो भवदेकदेशः। नामानि मे कुरु पदानि च विरिञ्चेत्यादौ रुरोद किल तेन स रुद्रनामा। एकादशाह्वयतया च विभिन्नरूपम् रुद्रौ विधाय दयिता वनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजाविरचनाय च सादरन्तम्। रुद्राभिसृष्टभयदाकृतिरुद्रसङ्घसम्पूर्यमाण भुवनत्रय भीतचेताः मामा प्रजासृजतपश्चरमङ्गलायेत्याचष्टत्तङ्कमलभूर्भवदीरितात्मा। तस्याथ सर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिराः क्रतुमुनिः पुलः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः। धर्मादिकानभिसृजन्नथ कर्दमञ्च वाणीविधाय विधिरङ्गजसङ्कुलोऽभूत् त्वद्बोधितैश्च सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विररामतमो विमुञ्चन् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन्निजाननगणाच्चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत्। जानन्नुपायमथ देहमजो विभज्य स्त्रीपुंसभावमभजन्मनु तद्वधूभ्याम् ताभ्यां च मानुषकुलानि विवर्धयंस्त्वम् गोविन्दमारुतपुरेश निरुन्धिरोगान्। इति श्रीमन्नारायणीये सृष्टिवैविध्यवर्णनं नाम
दशमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। ॐ श्री गुरुभ्यो नमः। हरिः ॐ। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रम् राधासहायमतिसुन्दर मन्दहासं वातालयेशमनिशं हृदि भावयामि। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं दशमं दशकं सृष्टिवैविध्यवर्णनम्। वैकुण्ठवर्धितबलोऽथ भवत्प्रसादात् अम्भोजयोनिरसृजत् किल जीवदेहान्। स्थास्नूनि भूरुहमयानि तथा तिरश्चाम् जातिं मनुष्यनिवहानपि देवभेदान्। मिथ्याग्रहास्मि मतिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां ससृष्ट्वा उद्दामतामसपदार्थविधानदूनः तेने त्वदीयचरणस्मरणौ विशुद्ध्यै। तावत् ससर्ज मनसा सनकं सनन्दम् भूयः सनातनमुनिं च सनत्कुमारम्। ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिका जगृहुर्नवाणी। तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमध्यतो जनिमृडो भवदेकदेशः। नामानि मे कुरु पदानि च हाविरिञ्चेत्यादौ रुरोद किल तेन स रुद्रनामा। एकादशाह्वयतया च विभिन्नरूपम् रुद्रौ विधाय दयिता वनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजाविरचनाय च सादरन्तम्। रुद्राभिसृष्टभयताकृतिरुद्रशङ्खसम्पूर्यमाण भुवनत्रयभीतचेताः मा प्रजासृजत पश्चरमङ्गलायेत्याचष्टतं कमलभूर्भवदीरितात्मा। तस्याथ सर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिराः क्रतुमुनिः पुलहः पुलस्त्यः। अंगादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः। धर्मादिकानभिसृजन्नथ कर्दमञ्च वाणी विधाय विधिरङ्गजसङ्कुलोऽभूत्। त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विरराम तमो विमुञ्चन्। वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन्निजाननगणात् चतुराननोऽसौ। पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत्।
जानन्नुपायमथ देहमजो विभज्य स्त्रीपुंसभावमभजन्मनु तद्वधूभ्याम् ताभ्यां च मानुषकुलानि विवर्धयंस्त्वम् गोविन्दमारुतपुरेश निरुन्धिरोगान् इति श्रीमन्नारायणीये सृष्टिवैविध्यवर्णनं नाम दशमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। ओम श्री गुरुभ्यो नमः। हरिः ओम। अथ ध्यानम्। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं दशमं दशकं सृष्टिवैविध्यवर्णनम्। वैकुण्ठवर्धितबलोऽथ भवत्प्रसादात् अम्भोजयोनिरसृजत् किल जीवदेहान्। स्थास्नूनि भूरुहमयानि तथा तिरश्चाम् जातिं मनुष्यनिवहानपि देवभेदान्। मिथ्याग्रहास्मि मतिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधाम् नः। तेने त्वदीयचरणस्मरणौ विशुद्ध्यै तावत् ससर्ज मनसा सनकं सनन्दम्। भूयः सनातनमुनिं च सनत्कुमारम् ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिका जगृहुर्नवाणी। तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमध्यतो जनिमृडो भवदेकदेशः। नामानि मे कुरु पदानि च हाविरञ्चेत्यादौ रुरोद किल तेन सरुद्रनामा। एकादशाह्वयतया च विभिन्नरूपम् रुद्रं विधाय दयितावनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्नः। प्राह प्रजाविरचनाय च सादरन्तम्। रुद्राभिसृष्टभयदाकृतिरुद्रसङ्घसम्पूर्यमाण भुवनत्रय भीतचेताः। मामा प्रजासृजतपश्चरमङ्गलायेत्याचष्टतं कमलभूर्भवदीरितात्मा। तस्याथ सर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिराः क्रतुमुनिः पुलः पुलस्त्यः। अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः। धर्मादिकान् अभिसृजन्नथ कर्दमञ्च वाणीं विधाय विधिरङ्गजसङ्कुलोऽभूत्। त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विररामतमो विमुञ्चन्। वेदान् पुराणनिवहानपि सर्वविद्याः
कुर्वन्निजाननगणात् चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमथ देहमजो विभज्य स्त्रीपुंसभावमभजन्मनु तद्वधूभ्याम् ताभ्यां च मानुषकुलानि विवर्धयंस्त्वम् गोविन्द मारुतपुरेश निरुन्धिरोगान् इति श्रीमन्नारायणीये सृष्टिवैविध्यवर्णनं नाम दशमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। ॐ श्री गुरुभ्यो नमः। हरिः ॐ। अथ ध्यानम्। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रम् राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं दशमं दशकं सृष्टिवैविध्यवर्णनम्। वैकुण्ठवर्धितबलोत्थभवत्प्रसादात् अम्भोजयो निरसृजत् किल जीवदेहान् स्थास्मीनि भूरुहमयानि तथा तिरश्चाम् जातिं मनुष्यनिवहानपि देवभेदान् मिथ्याग्रहास्मि मतिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां ससृष्ट्वा उद्दामतामसपदार्थविधानदूनः तेने त्वदीयचरणस्मरणौ विशुद्ध्यै तावत् ससर्ज मनसा सनकं सनन्दम् भूयः सनातनमुनिं च सनत्कुमारम् ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिका जगृहुर्नवाणी तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमध्यतो जनिमृडो भवदेकदेशः नामानि मे कुरु पदानि च हाविरिञ्चेत्यादौ रुरोद किल तेन स रुद्रनामा एकादशाह्वयतया च विभिन्न रूपम् रुद्रौ विधाय दयिता वनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजाविरचनाय च सादरन्तम् रुद्राभिसृष्टभयदाकृतिरुद्रसङ्घ सम्पूर्यमाण भुवनत्रयभीतचेताः मामा प्रजासृजतपश्चरमङ्गलायेत्याचष्टतं कमलभूर्भवदीरितात्मा तस्यात्थ सर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिरः क्रतुमुनिः पुलहः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः धर्मादिकानभिसृजन्नथ कर्दमञ्च वाणिविधाय विधिरङ्गजसङ्कुलोऽभूत् त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विररामतमो विमुञ्चन् वेदान् पुराणनिवहानपि सर्वविद्याः
कुर्वन् निजानन गणाच्च चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्मुपायमथ देहमजो विभज्य स्त्रीपुंसभावमवजन्मनु तद्वधूभ्याम् ताभ्यां च मानुषकुलानि विवर्धयंस्त्वं गोविन्द मारुतपुरेश निरुन्धिरोगान् इति श्रीमन्नारायणीये सृष्टिवैविध्यवर्णनन् नाम दशमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। ॐ श्री गुरुभ्यो नमः। हरिः ॐ। अथ ध्यानम्। पीताम्बरं करविराजितशङ्खचक्रकौमोदगी सरसिजं करुणासमुद्रम् राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् दशमं दशकं सृष्टिवैविध्यवर्णनम्। वैकुण्ठवर्तितफलोध भवत्प्रसादात् अम्भोजयो निरसृजत्खिल जीवदेहान् स्थास्नूनि भूर्हमयानि तथा तिरश्चाम् जातिं मनुष्यनिवहान विदेव भेतान् मिथ्याग्रहास्मि मतिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां ससृष्ट्वा उत्तामतामसपदार्थविधानधूनः तेने त्वदीयचरणस्मरणौ विशुद्ध्यै तावत् ससर्ज मनसा सनकं सनन्दम् भूयः सनातनमुनिं च सनत्कुमारम् ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिका जगृपूर्णवाणी तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमत्यधो जनिमृढो भवते कतेशः नामानि मे कुरु पदानि च हाविरिञ्चेत्यादौ रुरोध किल तेन स रुद्रनामा एकादशाह्वयतया च विभिन्नरूपम् रुद्रौ विधाय थयिता वनिताश्च तत्त्वा तावन्त्य तत्त च पदानि भवत्प्रणुन्नः प्राह प्रजाभिरचनाय च सादरन्तम् रुद्राभिसृष्टभयताकृतिरुद्रसङ्गसम्पूर्यमान भुवनत्रयभीतचेताः मामा प्रजा सृजतपश्चर मङ्गलाये याच्चष्टतं कमलभूर्भवतीरितात्मा तस्यादसर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिराः कृतमुनिः पुलः पुलस्त्यः अङ्गादजायद भृगुष्य वसिष्ठतक्षौ नारदस्य भगवन् भवदङ्घ्रितासः धर्मादिकानभिसृजन्नथ कर्दमञ्च वाणिविधाय विधिरङ्गज शङ्कुलोऽभूत् त्वद्बोधितैः सनकतक्षमुखैस्तनूजैः उद्बोधितश्च विरराम तमोऽपि मुञ्चन्
वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन्निजाननगणात् चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमततेहमचो विभज्य स्त्रीपुंसभावमभजन् मनुधत्पतूभ्याम् ताभ्यां च मानुषकुलानि विवर्धयंस्त्वम् गोविन्दमारुदपुरेश निरुन्धिरोगान् इति श्रीमन्नारायणीये सृष्टिवैविध्यवर्णनन् नाम दशमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। ओम श्री गुरुभ्यो नमः। हरिः ओम। अथ ध्यानम्। पीताम्बरं करविराजित शंख चक्र कौमोदकी सरसिजं करुणासमुद्रं राधा सहायमति सुन्दर मन्दहासं पातालयेशमनिशं हृदि भावयामि। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं दशमं दशकं सृष्टिवैविध्यवर्णनम्। वैकुण्ठवर्धित बलोथ भवत्प्रसादात् अम्भोजयो निरसृजत् किल जीवदेहान् स्थास्नूनि भूरुह मयानि तथा तिरश्चाम् जातिं मनुष्य निवहानपि देवभेदान् मिथ्याग्रहास्मि मतिराग विकोप भीतिः अज्ञानवृत्तिमिति पञ्चविधां सृष्ट्वा उद्दाम तामस पदार्थ विधानदूनः तेने त्वदीय चरण स्मरणौ विशुद्ध्यै तावत् ससर्ज मनसा सनकं सनन्दं भूयः सनातन मुनिञ्च सनत्कुमारम् ते सृष्टिकर्मणि तु तेन नियुज्यमानाः तत्पाद भक्तिरसिका जगृहुर्नवाणीम् तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमध्यथो जनि मृडो भवदेकदेशः नामानि मे कुरु पदानि च विरिञ्चेत् यादौ रुरोध किल तेन स रुद्रनामा एकादशा वयतया च विभिन्न रूपम् रुद्रौ विधाय दयिता वनिताश्च दत्त्वा तावन्त्य दत्त च पदानि भवत्प्रणुन्नः प्राह प्रजा विरचनाय च सादरन्तम् रुद्राभिसृष्ट भयदाकृति रुद्रसङ्घः सम्पूर्यमाण भुवनत्रय भीतचेताः मामा प्रजासृज तपश्चर मंगलायेत् याचश्च तं कमलभूर्भवदीरितात्मा तस्याथ सर्ग रसिकस्य मरीचिरत्रिः तत्राङ्गिरा क्रतुमुनिः पुलः पुलस्त्यः अंगादजायत्र भृगुश्च वसिष्ठ दक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः धर्माधिका अभिसृजन् नथ कर्दमञ्च वाणीं विधाय विधिरङ्गज संकुलो भूत् त्वद्बोधितैः सनकदक्ष मुखैस्तनूजैः उद्बोधितश्च विरराम तमो विमुञ्चन् वेदान् पुराण निवहानपि सर्वविद्याः कुर्वन् निजानन गणात् चतुराननोऽसौ
पुत्रेषु तेषु विनिधाय स सर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितो भूत् जानन्नुपायमथ देहमजो विभज्य श्रीपुंस भावमभजन् मनुतद्वधूभ्यां ताभ्यां च मानुषकुलानि विवर्धयंस्त्वम् गोविन्द मारुतपुरेश निरुन्धिरोगान् इति श्रीमन्नारायणीये सृष्टिवैविध्यवर्णनं नाम दशमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। ॐ श्री गुरुभ्यो नमः। हरिः ओम्। अथ ध्यानम्। पीताम्बरं परविराजितशङ्खचक्र कौमोदकी सरसिजं करुणासमुद्रम् राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं दशमं दशकं सृष्टिवैविध्यवर्णनम्। वैकुण्ठवर्धितबलोध भवत्प्रसादात् अम्भोजयो निरसृजत् किल जीवदेहान् स्थास्नूनि भूरुगमयानि तथा तिरश्चाम् जातिं मनुष्यनिवहा नभिदेव भेदान् नित्याग्रहास्मि मतिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां सृष्ट्वा उद्दामतामसपदार्थविधान तूनः तेने त्वदीयचरणस्मरणौ विशुद्ध्यै तावत् ससज्ज मनसा सनकं सनन्दं भूयः सनातनमुनिं च सनत्कुमारम् ते सृष्टिकर्मणि तु तेन नियुज्यमाणाः त्वत्पादभक्तिरसिका जगृहुर्नवाणी तावत् प्रकोपमुदितं प्रतिरुन्तथतोऽस्य भ्रूमध्यतो जनिमृडो भवदेकदेशः नामानि मे कुरु पदानि च हाविरिञ्चेत् यादौ रुरोद किल तेन स रुद्रनामा एकादशाक्वयतया च विभिन्नरूपं रुद्रौ विधाय दयिता-वनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजाविरचनाय च सादरन्तम् रुद्राभिसृष्ट भयता हृदि रुद्रशङ्ख सम्पूर्यमाण भुवन त्रयभीतचेताः मामा प्रजासृज तपश्चर मङ्गलायेत् याचष्टतं कमलभूर्भवदीरितात्मा तस्याधसर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिराः क्रतुमुनिः पुलहः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः धर्माधिकाणभिसृजन्नथ कर्तमञ्च वाणी विधाय विधिरङ्गज सङ्कुलो भूत् त्वद्बोधितैस्तनकदक्षमुखैस्तनूजैः उद्बोधितश्च विरराम तमो विमुञ्चन् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन् निजाननगणात् चतुरानन
चतुराननोऽसौ पुत्रेषु तेषु विनिधाय सर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमथ देहमजो विभज्य स्त्रीपुंसभावमभजन्मनुतत्त्वधूभ्या ताभ्याञ्च मानुषकुलानि विवर्धयंस्त्वम् गोविन्दमारुतपुरेश निरुन्धिरोगान् इति श्रीमन्नारायणीये सृष्टिवैविध्यवर्णनं नाम दशमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। श्री गुरुभ्यो नमः। हरिः ओम्। अथ ध्यानम्। पीताम्बरं करविराजित शङ्खचक्र कौमोदकी सरसिजं करुणासमुद्रम् राधा सहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं दशमं दशकं सृष्टिवैविध्यवर्णनम् वैकुण्ठवर्धितबलोऽथ भवत्प्रसादात् अम्भोजयो निरसृजत् किल जीवदेहान् स्थास्नूनि भूरुहमयानि तथा तिरश्चाम् जातिं मनुष्यनिवहानपि देवभेदान् मिथ्याग्रहास्मि मतिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां सृष्ट्वा उद्दामतामसपदार्थविधानदूनः तेने त्वदीयचरणस्मरणौ विशुद्ध्यै तावत् ससर्ज मनसा सनकं सनन्दम् भूयः सनातनमुनिं च सनत्कुमारम् ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिका जगृहुर्नवाणीम् तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमध्यतो जनिमृडो भवदेकदेशः नामानि मे कुरु पदानि च विरिञ्चेत् यादौ रुरोद किल तेन स रुद्रनामा एकादशाह्वयतया च विभिन्नरूपम् रुद्रौ विधाय दयिता वनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजाविरचनाय च सादरन्तम् रुद्राभिसृष्टभयदाकृतिरुद्रसङ्घ सम्पूर्यमाण भुवनत्रयभीतचेताः मा प्रजा सृजत पश्चरमङ्गलायेत्याचष्टतं कमलभूर्भवदीरितात्मा तस्याथ सर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिराः क्रतुमुनिः पुलः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः धर्मादिकानभिसृजन्नथ कर्दमञ्च वाण्यौ विधाय विधिरङ्गजसङ्कुलोऽभूत् त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विरराम तमो विमुञ्चन्
वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन्निजानन गणा चतुराननौसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमथ देहमजो विभज्य स्त्रीपुंसभावमभजन्ममनुद्वधूभ्याम् ताभ्यां च मानुषकुलानि विवर्धयंस्त्वम् गोविन्द मारुतपुरेश निरुन्धिरोगान् इति श्रीमन्नारायणीये सृष्टिवैविध्यवर्णनं नाम दशमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते ओम श्री गुरुभ्यो नमः। हरिः ओम। अथ ध्यानम्। पीताम्बरं करविराजित शङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रम् राधा सहायमति सुन्दरमन्दहासम् वातालयेशमनिशं हृदि भावयामि। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं दशमं दशकं सृष्टिवैविध्यवर्णनम्। वैकुण्ठवर्धितबलोऽथ भवत्प्रसादात् अम्भोजयोनिरसृजत् किल जीवदेहान् स्तास्नूनि भूरुहमयानि तथा तिरश्चाम् जातिं मनुष्यनिवहानपि देवभेदान् मिथ्याग्रहास्मि मतिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां सृष्ट्वा उद्दामतामसपदार्थविधानदूनः तेने त्वदीयचरणस्मरणविशुद्ध्यै तावत् ससर्ज मनसा सनकं सनन्दम् भूयः सनातनमुनिं च सनत्कुमारम् ते सृष्टिकर्मणि तु तेन नियुज्यमानाः तत्त्वादभक्तिरसिका जगृहुर्नवाणीम् तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमध्यतो जनिमृडो भवदेकदेशः नामानि मे कुरु पदानि चहाविरिञ्चेत्यादौ रुरोद किल तेन सरुद्रनामा एकादशाह्वयतया च विभिन्नरूपम् रुद्रौ विधाय दयिता वनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजाविरचनाय च सादरन्तम् रुद्राभिसृष्टभयदाकृतिरुद्रसङ्घ सम्पूर्यमाण भुवनत्रय भीतचेताः मामा प्रजासृज तपश्चरमङ्गलाये त्याचस्ततं कमलभूर्भवदीरितात्मा
तस्याथ सर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिराः क्रतुमुनिः पुलः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः धर्मादिकानभिसृजन्नत कर्तमञ्च वाणी विधाय विधिरङ्गजसङ्कुलोऽभूत् त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विररामतमो विमुञ्चन् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन्निजाननगणाच्चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमथ देहमजो विभज्य स्त्रीपुंसभावमभजन्मनु तद्वधूभ्याम् तभ्यां च मानुषकुलानि विवर्धयंस्त्वम् गोविन्द मारुतपुरेश निरुन्धिरोगान् इति श्रीमन्नारायणीये सृष्टिवैविध्यवर्णनं नाम दशमं दशकं समाप्तम् नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन् नमस्ते। हरि ओम। ओम श्री गुरुभ्यो नमः। अथ ध्यानम्। पीताम्बरङ्कर विराजित चङ्गचक्र कौमोदगी सरसिजं करुणासमुद्रम् राधा सहाय मदिसुन्दर मन्दहासम् वातालयेश मनिषं हृदि भावयामि। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् दशमं दशकं सृष्टिवैविध्यवर्णनम्। वैकुण्ठवर्धित बलोद भवत्प्रसादात् अम्भोजयोनिरसृजत् किल जीवदेकान् स्तास्नूनि भूरुकमयानि तथाधिरश्चाम् जातिं मनुष्यनिवहानपि देवभेदान् मिथ्याग्रकास्मि मतिराकविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां सृष्ट्वा उद्दामतामस पदार्थ विधान दूनक तेने द्वितीय चरण स्मरणौ विशुद्ध्यै तावत् ससर्ज मनसा सनकं सनन्दम् भूयः सनातन मुनिञ्च सनत्कुमारम् ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिका जकृकुर्नवाणीम् तावत् प्रकोपमुदितं पतिरुन्तदोऽस्य भ्रूमत्यदो जनिमृडो भवतेकदेशः नामानि मे कुरु पतानि च हाविरिञ्चेत् यादौ रुरोड किल तेन सरुद्रनामा एकादशाक्वयतया च विभिन्न रूपम् रुद्रौ विधाय दयिता वनितश्च दत्त्वा तावत्यतत्त च पदानि भवत्
प्रणुन्नः प्राह प्रजा विरचनाय च प्राह प्रजा विरचनाय च सादरन्तम् रुद्राभिसृष्ट भयदाकृति रुद्रसङ्ग सम्पूर्यमाण भुवनत्रय भीतचेताः मामा प्रजासृज तपश्चर मङ्गलाये यासष्टतं कमलभूर्भवधीरिदात्मा तस्यात सर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिरकृतुमुनिः पुलः पुलस्त्यक अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासक धर्मातिकान् अभिसृजन् नतकर्दमञ्च वाणियुविदाय वितिरङ्गजसङ्गुलोऽभूत् त्वत्कोदितैः सनकदक्षमुखैस्तनूजैः उद्बोधिदक्ष विरराम तमो विमुञ्चन् वेदान् पुराणनिवहानभि सर्वविद्याः कुर्वन्निजानन गणचतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमतदेकमजो विभज्य स्त्रीपुंसभावमभजन्मनु तत्त्वधूप्याम् ताभ्यां च मानुषकुलानि विवर्तयंस्त्वम् गोविन्द मारुतपुरेश निरुन्धिरोकान् इति श्रीमन्नारायणीये सृष्टिवैविध्यवर्णनं नाम दशमं दशकं समाप्तम् नारायण अखिल गुरो भगवन्नमस्ते नारायण अखिल गुरो भगवन्नमस्ते